सप्तमोऽध्यायम् प्रारम्भः। ध्यानम्। ॐ ध्यायेयं रत्नपीठे सुखकल पठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शिशि शकलधरां वल्लकीं वादयन्तीं कल्काराबद्धमालां निजमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालाम्। ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्ड पुरोगमाः चतुरङ्गबलोपेता ययुरभ्युज्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् उद्यमम् चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्यावदनं वशीवर्णमभूत्तदा भृकुटीकुटिलात्तस्या ललाटफलकाद्धृतम् कालीकरालवदना विनिष्क्रान्ता सिपासिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्कमांसादिभैरवा अतिविस्तारवदना जिह्वालरणभीषणा निमग्ना रक्तवदना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षेत तद्बलम् पार्ष्टिग्राहाङ्कुशग्राही योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधम् तुरगैरथम् सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्ति भैरवम् एकनिजग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य जीवान्यमुरसान्यमुपोधयतु तैर्युक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथिनान्यपि बलिनां तत्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षेच्चान्यानन्यांश्चाताडयत्तथा असिना विहताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा दण्डोऽभिदुद्राव तां कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमम् भैरववादिनी कालीकरालवक्त्रान्तः दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहम् देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्ते नाशिनाच्छिनतु अथ मुण्डोऽभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतं रुषा हतशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेदे भजातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ
ఉవాచ కాళీం కళ్యాణీ లలితం చండికావచః యస్మాచ్చందని చ ముండని చ గృహీత్వా తముపాగత చాముండేతి తతో లోకే ఖ్యాతా దేవి భవిష్యసి. ఓం ఇది శ్రీమార్కండేయ పురాణే సావర్ణికే మన్వంతరే దేవీ మాహాత్మ్యే చండముండవధో నామ సప్తమోऽధ్యాయః.